माला अमृतपात्र विद्या व्याघ्राजिनादेन्द्रुपणीन्द्रयुक्तं योगीन्द्रपर्जन्यमनःसरोजा भृङ्गं भजेहं हृदि दक्षिणास्य स्फुटवटनिकटस्थं स्तूयमानप्रभासम् पटुभुजतटबद्धव्याघ्रचर्मोत्तरीयं चटुलनिलनेत्रं चन्द्रचूडं मुनीशं स्फटिकपटलदेहं भावये दक्षिणास्यम् अवाहये सुन्दरनागभूषम् विज्ञानमुद्राञ्चितपञ्चशाखं भस्माङ्गरागेण विराजमानं श्रीदक्षिणामूर्तिमहात्म्यरूपं सुरवर्णरत्नमलवज्रनीला माणिक्यमुक्तामणियुक्तपीठे स्थिरो भवत्वं वरदो भवत्वं संस्थापयामि स्वरदक्षिणास्य श्रीजाह्नवी निर्मलतोयमीषा चार्गर्धमानीय समर्पयिष्ये प्रसन्नवक्त्राम्बुजलोकभङ्गालत्रयेहं तव दक्षिणास्य कस्तूरिका मिश्रमिदं गृहाण रुद्राक्षमालाभरणाङ्किताङ्ग कालत्रया जगन्निवास पाद्यं प्रदास्ये हृदि दक्षिणास्य मुदाहमानन्दसुरेन्द्रवन्द्या गङ्गानदीतोयमिदं हि दास्ये तवाधुना च च मनौ कुरुष्व श्रीदक्षिणामूर्तिगुरुस्वरूपा सर्पि मधुशर्करादिभिः प्रसेचये पञ्चामृतमिदस्नानं दक्षिणास्य कुरु प्रभु वेदान्तवेद्याखिलशूलपाणि ब्रह्मो मरे उपेन्द्र स्नानं कुरुष्वामलकाङ्गतो ये सुवासितेऽस्मिन् कुरु कौशेयवस्त्रेण च मार्जयामि देवेशराङ्गानि तवामलानि प्रसन्ना श्रीदक्षिणास् अखिलोकपाला सुवर्णतन्तुद्भुवमग्रमीषा यज्ञोपवीतं परिधत्स्वदे विशालबाहुदर पञ्चवक्त्रा श्रीदक्षिणा सुखस्वरूपा। कस्तूरिका चन्दनकुङ्कुमादी विमिश्रगन्धं मणिपात्रसंस्थं समर्पयिष्यामि मुदा महात्मा गौरीमनोवस्थितदक्षिणा स्या सुभाक्षतैः सुभतिलैः सुमिश्रैः सम्पूजयिष्ये भवतः परमात्मन। तदेकनिष्ठेन समाधिनाधा सदाहमानन्दसुदक्षिणा சுரத்னகாங்கேய கிரீட சுரத்ங்கேயம் ஹாராங்கு கங்கணமேலேந்தூடாமீதா மூத்திமம் பஜாமி मुक्तामणिस्थापितकर्भुरप्रसूनैः सदाहं परिपूजयिष्ये कुक्षिप्रपुष्टा किलोकजाला श्रीदक्षिणामूर्तिमहत्स्वरूपं दशाङ्गधूपं परिकल्पयामि नाना मेधाख्य सर्वज्ञ बुधेन्द्रपूज्या दिगम्बरस्वीकुरु दक्षिणास्य अद्य सम्मिश्रमिमं प्रदीपं वर्तित्रयाणेऽन्वितमग्नियुक्तं गृहाण श्रीदक्षिणा मूर्तिगुरुप्रसीद सा योदनं निर्मलसूपशाखा भक्ताजसंयुक्तधति प्रसिक्तं कपित्तसद्राक्षपलैश्च भक्षय दक्षिणास्य गुडाम्बुसत्सैन्धवयुक्ततक्रम् कर्पूरपाटीरलभङ्गयुक्तं यज्ञेश कामान्तकपुण्यमूर्ते का पिबोधकं निर्मलदक्षिणास्य विमार्गनिर्यज्जलमाशुदेवा कुरुत्तरापोषणमभ्रकेश प्रक्षालनं पाणियुगस्य सर्वा गण्डूषमापादय दक्षिणा स्या नाचमनं कुरु स्वस्थो भवं त्वं मम चाग्रभागे चिदा निर्मलपूर्णिकामा विनिर्मितं पावनदक्षिणा स्या ताम्बूलमज्जप्रतिसङ्गृहाणा కర్పూర కర్పూరముక్తణిచూర్ణయక్త సుపర్ణపర్ణన్వితపూగ్ మనేకూపాక్షిణా నీరాజనౌ నిర్మల పాత్ర కర్పూరసందీపితమౌ करोमि वामेश तवोपरीदौ व्यामाकृते शङ्करदक्षिणा ततः परं दर्पणमीश पश्य स्वच्छं जगद्दीपितचक्रभास्वत् माणिक्यमुक्तामणिहेमनीला मनीला विनिर्मितं पावनदक्षिणास्य मन्दारपङ्केरुहकुन्दजाजी सुगन्धपुष्पाञ्जलिमर्पयामि त्रिशूलढक्काञ्चितपाणियुग्मा ते दक्षिणामूर्तिविरूपधारिन् प्रदक्षिणौ सम्यगं करिष्ये कालत्रये त्वां करुणाभिरामं शिवामनोनाथममापराधौ क्षमस्वयज्ञे स्वरदक्षिणा स्या नमो नमः पापविनाशनाय नमो नमः कन्यभवार्चिताय नमो नमः कृष्णहृदिस्थिताय श्रीदक्षिणा मूर्तिमहेश्वराय श्रीदक्षिणा मूर्तिमहेश्वराय मुद्राक्षमाला अमृतपात्रविद्या व्याघ्राजिनादेन्द्रुपणीन्द्रयुक्तं योगीन्द्रपर्जन्यमनःसरोजा भृङ्गं भजेहं हृदि दक्षिणास्य स्फुटवटनिकटस्थं स्तूयमानप्रभासम् व्याघ्रचर्मोत्तरीयम् चटुलनिटिलनेत्रं चन्द्रचूडं मुनीशं स्फटिकपटलदेहं भावये दक्षिणास्यम् अवाहये सुन्दरनागभूषम् विज्ञानमुद्राञ्चितपञ्चशाखं भस्माङ्गरागेण विराजमानं श्रीदक्षिणामूर्तिमहात्म्यरूपं सुरवर्णरत्नमलवज्रनीला माणिक्यमुक्तामणियुक्तपीठे स्थिरो भवत्वं वरदो भवत्वं संस्थापयामि स्वरदक्षिणास्य श्रीजाह्नवी निर्मलतोयमीषा चार्गर्धमानीय समर्पयिष्ये प्रसन्नवक्त्राम्बुजलोकभ्य कालत्रयेऽहं तव दक्षिणास्य कस्तूरिका मिश्रमिदं गृहाण रुद्राक्षमालाभरणाङ्किताङ्ग कालत्रया बाध्यजगन्निवास पाद्यं प्रदास्ये हृदि दक्षिणास्य मुदाहमानन्दसुरेन्द्रवन्द्या तोयमिदं हि दास्ये तवाधुना च च मनौ कुरुष्व श्रीदक्षिणामूर्तिगुरुस्वरूपा सर्पि पयोदधि मधुशर्करादिभिः प्रसेचये पञ्चामृतमिदस्नानं दक्षिणास्य कुरु प्रभु वेदान्तवेद्याखिलशूलपाणि ब्रह्मो मरे उपेन्द्र सुरेन्द्रवन्द्य स्नानं कुरुष्वामलकाङ्गतो ये सुवासितेऽस्मिन् कुरु कौशेयवस्त्रेण च मार्जयामि देवे सराङ्गानि तवामलानि प्रज्ञाख्यलोकत्रितयप्रसन्ना श्रीदक्षिणास्याखिलोकपाल मग्रमीशा यज्ञोपवीतं परिधत्स्वदे विशालबाहुदर पञ्चवक्त्रा श्रीदक्षिणामूर्तिसुखस्वरूपा कस्तूरिका चन्दनकुङ्कुमादी विमिश्रगन्धं मणिपात्रसंस्थम् समर्पयिष्यामि मुदा महात्मन् गौरी मनोवस्ति तदक्षिणा स्यात् सुभाक्षतैः सुभतिलैः सुमिश्रैः सम्पूजयिष्ये भवतः परमात्मन् तदेकनिष्ठेन समाधिनाधा

मुक्तामणिस्थापितकर्भुरप्रसूनैः सदासं परिपूजयिष्ये कुक्षिप्रपुष्टा किलोकजाला श्रीदक्षिणामूर्तिमहत्स्वरूपं दशाङ्गधूपं परिकल्पयामि नाना मेधाख्य सर्वज्ञबुधेन्द्रपूज्या दिगम्बरस्वीकुरु दक्षिणास्य अद्य सम्मिश्रमिमं प्रदीपं वर्तित्रयाणेऽन्वितमग्नियुक्तं गृहाण योगीन्द्रमयार्पितं भू श्रीदक्षिणा मूर्तिगुरुप्रसीद सा योदनं निर्मलसूपशाखा भक्ताजसंयुक्तधति प्रसिक्तं कपित्थसद्राक्षपलैश्च सा पोषणं भक्षय दक्षिणा गुडाम्बुसत्सैन्धवयुक्ततक्रम् कर्पूरपाटीरलभङ्गयुक्तं यज्ञेश कामान्तकपुण्यमूर्ते का पिबोधकं निर्मलदक्षिणास्य भिमार्गनिर्यज्जलमाशुदेवा कुरुत्तरापोषणमभ्रकेश प्रक्षालनं पाणियुगस्य सर्वा गण्डूषमापादय दक्षिणा स्या जले नाचमनं कुरुष्या स्वस्थो भवं त्वं मम चाग्रभागे चिदा कृते विनिर्मितं विनिर्मितमुपावनदक्षिणा स्या ताम्बूलमज्जप्रतिसङ्गृहाणा కర్పూర ముక్త మణి చూర్ణ యుక్తం సువర్ణ పర్ణాంవిత పూగ ఖండా మనేక రూపా కృతి దక్షిణాస్య నీ రాజనౌ నిర్మల పాత్ర సంస్థం కర్పూర సందీపిత మచ్చరూపం करोमि मामेश तवोपरीदं व्यामाकृते शङ्करदक्षिणा ततः परं दर्पणमीश पश्य स्वच्छं जगद्दीपितचक्रभास्वत् माणिक्यमुक्तामणिहेमनीला मनीला विनिर्मितं पावनदक्षिणास्य मन्दारपङ्केरुहकुन्दजाजी सुगन्धपुष्पाञ्जलिमर्पयामि त्रिशूलढक्काञ्चितपाणियुग्मा ते दक्षिणामूर्तिविरूपधारिन् प्रदक्षिणौ सम्यगं करिष्ये कालत्रये त्वां करुणाभिरामं शिवामनोनाथममापराधौ क्षमस्वयज्ञे स्वरदक्षिणा स्या नमो नमः पापविनाशनाय नमो नमः कन्यभवार्चिताय नमो नमः कृष्णहृदिस्थिताय श्रीदक्षिणा मूर्तिमहेश्वराय श्रीदक्षिणा मूर्तिमहेश्वराय इति मानसिकपूजास्तोत्रम् सम्पूर्णम्